अष्टमोऽध्यायः। ब्रह्मोवाच सर्गोऽयं कथितस्ताद यत्पृष्टोऽहं त्वयाधुना गुणानां रूपसंस्थां वै शृणुष्वैकाग्रमानसः सत्वं प्रीत्यात्मगं ज्ञेयं सुखात् प्रसीदि समुद्भवः आर्जवं च तदा सत्यं शौचं श्रद्धा क्षमा धृतिः अनुकम्पा तदा लज्जा शान्ति सन्तोष एव च एतैः सत्त्वप्रतीतिश्च जायते निश्चला सदा श्वेतवर्णं तदा सत्त्वं धर्मे प्रीतिकरः सदा सच्छ्रद्धोत्पादकं नित्यम् अस्रज्जद्दा निवारकं सात्वगी राजसी चैव तामसी च तदा परा श्रद्धा तु त्रिविधा प्रोक्ता मुनिभिस्तत्त्वदर्शिभिः रक्तवर्णं रजप्रोक्तम् अप्रीतिकरमद्भुतम् अप्रीतिर्दुःखयोगत्वात् भवत्येव सुनिश्चिता प्रद्वेषादत्तदा द्रोहो मत्सरस्तम्भ एव च उत्कण्ठा च तदा निद्रा श्रद्धा तव च राजसी मानो मदस्तदा गर्भो रजसा किल जायते प्रत्येतव्यं रजस्त्वन्दैर्लक्षणैश्च विचक्षणैः कृष्णवर्णतमप्रोक्तं मोहनं च विषादकृत् आलस्यं च तदा ज्ञानं निद्रा दैन्यं भयं तदा विवादश्चैव कार्पण्यं कौडिल्यं रोष एव च वैषम्यं वादिनास्तिक्यं परदोषानुदर्शनं प्रत्येतव्यं तमस्त्वैतैर्लक्षणैः सर्वदा बुधैः तामस्या श्रद्धया युक्तं परतापोपपादकम् सत्यं प्रकाशयितव्यं नियन्तव्यं रजस्तदा संहर्तव्यं तमः कामं जनेन शुभमिच्छदा अन्योन्याभिभवाचैते विरुध्यन्ति परस्परं तदान्योन्याश्रया सर्वे न तिष्ठन्ति निराश्रयाः सत्वं न केवलं क्वापि न राजो रजो न तमस्तदा मिलिताशः सदा सर्वे तेनान्योन्याश्रया स्मृताः अन्योन्यं मिथुना चैव विस्तारं कथयाम्यहं शृणु नारद यज्ञात्वा मुच्यते भवबन्धनात् सन्देहोऽत्र न कर्तव्यो ज्ञात्वेत्युक्तं मया वचक ज्ञातं तदनुभूतं यत् परिज्ञातं फले सति श्रवणादर्शना चैव सबध्येव महामदे संस्कारानुभावच्चैव परिज्ञातं न जायते श्रुतं तीर्थं पवित्रं च श्रद्धोपन्नं च राजसी निर्गतस्तत्र तीर्थे वै दृष्टं चैव यदा श्रुतं स्नानस्तत्र कृतं कृत्यं दत्तं दानं च राजसं स्थितस्तत्र क्रियत्कालं रजो गुणः समावृतं रागेश्वशाननिर्मुक्तः कामक्रोधः समावृतः पुनरेव गृहं प्राप्तो यदा पूर्वं तदा स्थितः श्रुतं न च नानुभूतं वै तेन तीर्थं मुनीश्वर न प्राप्तं च फलं यस्मात् अश्रुतं विद्धि नारद निष्पापत्वं बलं विद्धि तीर्थस्य मुनिसत्तम कृषे फलं यदा लोके निष्पन्नानस्य भक्षणं पापदेहविकाराये कामक्रोधादयः परे लोभो मोहस्तदा तृष्णा द्वेषारागस्तदा मदः असूयेर्ष्या क्षमा शान्तिः पावन्येतानि नारद न निर्गतानि देहातु तावत् पावयुधो नरक कृते तीर्थे यदैतानि देहान निर्गतानि चेत् निष्फलश्रम एवैकः कर्षकस्य यदा तदा श्रमेणापीडितं क्षेत्रं कृष्टा भूमिः सुदुर्घटा उत्तं बीजं महर्खडं च हिता वृत्तिरुदाहृदा अहोरात्रं परिक्लिष्टो रक्षणार्थं फलोत्सुकः काले सुप्तस्तु हेमन्ते वने व्याघ्रादिर्भिर्वृशं भक्षितं शलभैः सर्वं निराशश्चकृतः पुनः तद्वत्तीर्थश्रमः पुत्र कष्टदो न फलप्रदः सत्वं समुत्कटं जातं प्रवृद्धं शास्त्रदर्शनात् वैराग्यं तत्फलं जातं तामसार्थेषु नारद प्रसह्याभिभवत्येव तद्रजस्तमधिभुवे रजः समुत्कटं जातं प्रवृद्धं लोभयोगदः तत्तदा बिभत्येव तमः सत्त्वे तदा उभे तमस्तत्तोत्कटं भूत्वा प्रवृद्धं मोहयोगदः तत्सत्त्वरजसी चोभे सङ्गम्याभिभवत्यपि
विस्तरं कथयाम्यद्य यदाभिभवतीति वै यदा सत्त्वं प्रवृद्धं वै मदिर्धर्मे स्थिता तदा न चिन्तयति बाह्यात् अर्थं रजस्तमसमुद्भवम् अर्थं सत्त्वसमुद्भुतं गृह्णादि न च नाद्यते अनासाया कृतं शार्दं धर्मं यज्ञं च वाञ्छति सात्विकेष्वेव भोगेषु कामं वै कुरुते तदा राजसेषु न मोक्षार्थं तामसेषु पुनः कुतः एवं जित्वा रजः पूर्वं ततश्च तमसो जयः सत्त्वं च केवलं पुत्र तदा भवति निर्मलं यदा रजः प्रवृद्धं वै त्यक्त्वा धर्मान् सनातनान् अन्यदा करुते धर्मान् श्रद्धां प्राप्य तु राजसीं राजसाधर्दभं वृद्धिः तया भोगस्तु राजसः सत्त्वं विनिर्गतं तेन तमसश्चाभिनिग्रहः यदा तमो विवृद्धं स्याद् उत्कडं सम्बभूवः तदा वेदेन विश्वास्यो धर्मशास्त्रे तदैव च श्रद्धां च तामसीं प्राप्य करोति दत्ति च धनात्यहं द्रोहं सर्वत्र कुरुते न शान्तिम् अधिगच्छति जित्वा सत्त्वरजश्चैव क्रोधनो दुर्मदिषटः वर्तते कामचारेण भावेषु विततेषु च एवं सत्त्वं न भवति रजश्चैकं तमस्तदा सहैवाश्रित्य वर्तन्ते गुणामिथुनधर्मिणः रजो विना न सत्त्वं स्यादे च सत्त्वं विना क्वचित् तमो विना न चैवेते वर्तन्ते पुरुषर्भ तमस्ताभ्यां विहीनं तु केवलं न कदाचन सर्वे मिथुनधर्माणो गुणाकार्यान्तरेषु वै अन्योन्यः संश्रिता सर्वे तिष्ठन्ति च वियोजिताः अन्योन्यजनकाश्चैव यदप्रसवधर्मिणः सत्त्वं कदाचिच्च रजस्तमसि जनयत्युत कदाचित्तु रजः सत्त्वं तमसि जनयत्यपि कदाचित्तु तमः सत्त्वं रजसि जनयत्युभे जनयत्येवनं न्यूनं मृदुपिण्डश्च खडं यथा बुद्धिस्थास्ते गुणाः कामान् बोधयन्ति परस्परं देवदत्त विष्णुमित्र यज्ञदत्तादयो यथा यदा स्त्रीषु पुरुषैश्चैव मिथुनौ च परस्परं तदा गुणा समायान्ति युग्मभावं परस्परं रजसो मिथुने सत्त्वं सत्त्वस्य मिथुने रजक उभे ते सत्त्वरजसि तमसो मिथुने विदुः नारद उवाच इत्येतत् कथितं पित्रा गुणरूपमनुत्तमं श्रुत्वाप्येतस्त एवाकं ततो पृच्छं पितामहम् इति ते श्रीदेवी भागवते तृतीयस्कन्धे अष्टमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द।